इति अहं चिन्तयामि। आचार्याः अपि अत्र आगताः इदानीं। तेषां किञ्चित् सुपरिचिताः एव छात्रवत्सलाः भवतां सर्वेषां। तथापि किञ्चित् निमेषद्वये तावत् तेषां परिचयं किञ्चित् दत्त्वा अनन्तरम् आरभामः। आचार्य आरभामि। तत्र दीपप्रज्वालनम् अपि च मङ्गलाचरणं सञ्जातम्। अस्तु अस्तु। अस्माकं तत्र आचार्याः धनञ्जयमहोदयाः नानाशास्त्रपारङ्गताः, विशिष्य न्याय वेद वेदान्त आगमशास्त्रेषु कृतभूरिपरिश्रमाः। अस्माकं MIT IIKS संस्थायाः वरिष्ठ अध्यापकाः, अस्माकं मार्गदर्शकाः, संस्थायाः अपि मार्गदर्शकाः। तेषामेव सङ्कल्पः श्रीकृष्णलीलामृतम् इति एकसप्ताहात्मकम् एवं कार्यक्रमः। इदानीं अद्यत्वे तावत् पूर्णप्रज्ञविद्यापीठे बेङ्गलूरुनगरे आगमविभागे प्रोफेसर् रूपेण कार्यं कुर्वाणः सन्ति अस्माकम् आचार्यः। तत्र एतद् एकमेव आचार्येणैव उक्तं, तदेव किञ्चित् कथयामि। एतत् न केवलम् आध्यात्मपरतया किन्तु व्यवहारपरतया अपि अत्र दैनन्दिनजीवने अस्माकं यादृशसमस्याः वा प्रश्नाः आगच्छन्ति मनसि, तेषां समाधानं तावत् एतादृशप्रबन्धेषु अवश्यं साक्षात् वा परम्परया वा लभ्यते इत्येव मम विश्वासः। विलम्बम् अकृत्वा अहं प्रार्थये आचार्य धनञ्जयमहोदयं तत्र अस्य सप्ताहात्मक कार्यक्रमस्य प्रथमदिनस्य प्रबन्धस्य आरम्भं कर्तुम्। आचार्य। श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजोवारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। सर्वेभ्यो नमांसि। प्रथमं क्षमां याचे, कश्चन विलम्बो जातः। कार्यालयात् आगमनसन्दर्भे महती वृष्टिः इति कारणेन विलम्बोऽपि जातः। अस्तु, अनुसरामः। प्रायः अत्र सर्वे मम परिचिताः एव वर्तन्ते। भवन्तः सर्वे जानन्ति, सुषमा भगिनी किञ्चित् मम विषये अधिकमेव उक्तवती इति। नूतनाश्चेत् एवं सत्यं स्यात् इति चिन्तयेयुः, परन्तु अयं खलु आचार्यः इति अस्ति भावना इति अहं जाने। अस्तु, साक्षी वर्तन्ते आचार्य अत्र सर्वे साक्षीभूताः। तेषां प्रीतिः अस्ति, जानामि। श्रीमद्भागवत महापुराणस्य विषये अहं मम कक्षायां तदा तदा वदामि। सर्वेपि उत्साहेन शृण्वन्ति। तत्र विशेषः इत्युक्ते सर्वेपि श्लोकानाम् उच्चारणसन्दर्भे महान्तम् आनन्दम् अस्माकं छात्राः अनुभवन्ति। तेन अहं ज्ञातवान् किमर्थम् एतेषां पुरतः एकवारं श्रीमद्भागवतस्य श्रवणम् अहं न कारयेयम् इति कारणेन
मनसि भावना आगता, प्रायः कृष्णस्य प्रेरणा भगवतः इति मन्ये। तत्रापि समग्रं भागवतं वक्तव्यम् इत्यपि मनसि अस्ति, परन्तु एकस्मिन् सप्ताहे अर्थात् घण्टासप्तके सप्ताहः इति तु विरोधाभासः। आह शब्दस्य दिनम् इत्यर्थः। आदिनं श्रवणेन सप्ताहः कर्तुं शक्यते। परीक्षिन्महाराजः अपि तथैव श्रुतवान्। तर्हि एवं चिन्तितवान्, प्रतिवर्षं किञ्चित् एकं स्कन्धम् इति कृत्वा किञ्चित् अहं श्रावयामि इति। मम बहुशः अवकाशः बेङ्गलूरुनगरे, हैदराबाद्-नगरे सर्वत्र भवति। तत्र कन्नडभाषया वा तेलुगुभाषया वक्तुम् अवसरः लभ्यते एव भगवतः अनुग्रहेण। परन्तु संस्कृतभाषया यदि वदामि तर्हि श्रोतुं के सन्ति? भवन्तः एव। MIT मध्ये मम ये परिचिताः सन्ति ते एव संस्कृतेन श्रोतुम् उत्सुकाः सन्ति। अत्रैव मम अवकाशः वर्तते। अतः भवन्तः सर्वेपि आगताः इति कारणेन प्रथमं भवतां सर्वेषां कृते अहं धन्यवादान् वितरामि। अपि च अत्र कश्चन अवकाशः संस्थया कल्पितः अस्ति। अस्तु, अहं इष्टवान् भागवतं वक्तुम् इति कारणेन तत्र वेदिका दातव्या इति नास्ति। आचार्य को वा शृणोति, मास्तु बोर् सब्जेक्ट् इत्यादिकं वदन्ति चेत् अहं कथं वा अग्रे गन्तुम् उत्सहे इति कारणेन अत्रत्याः संस्थायाः अधिकारिणः अस्माकं सुषमा भगिनीम् आरभ्य ये संस्थायाः सम्बद्धाः जनाः अधिकारिणश्च वर्तन्ते, तान् सर्वानपि आदौ अहं धन्यवादेन सन्तोषयामि। अग्रे विषयं गच्छामश्चेत्, साक्षात् प्रवेशश्चेत्, श्रीमद्भागवत महापुराणं प्रथमं पुराणं भागवतपुराणं। पुराणम् इति श्रवणेन अस्माकं मनसि जायते पुराणं नाम प्राचीनम्। वस्तुगत्या महर्षेः यास्कस्य निरुक्तिः अस्ति, पुरापि यत् नवं तत् पुराणं। पुरा न इति शब्दद्वयमस्ति। पुरा इति शब्दः प्राचीनम् इति सूचयति, तर्हि न इति शब्दः नवीनम् इत्यर्थं सूचयति। नाम यत्र कुत्रापि द्वापरयुगे प्रवृत्ता कथा, परन्तु अद्यापि नूतनमस्ति। 28तमे अस्मिन् घोरे कलियुगेपि तस्य सान्दर्भिकता अस्ति इति श्रीमद्भागवत महापुराणस्य वैशिष्ट्यं वर्तते। तत्रापि भागवतपुराणम् इति अस्मिन् विषये किञ्चित् वक्तव्यमस्ति। कृष्णलीलामृतम् इति कारणेन वस्तुगत्या कृष्णस्य जन्म आरभ्य अवतारम् आरभ्य वक्तव्यं, किन्तु भागवतस्य वैशिष्ट्यं वक्तुम् अहम् अवतारसमाप्तिकाले इदानीं गच्छामि। श्रीकृष्णः अवतारं समापितवान्, समापयितुम् उद्युक्तवान्। किमर्थमित्युक्ते ब्रह्मादि सर्वे देवाः आगत्य भगवन्तं शरणं गच्छन्ति। अवतार कार्यं समाप्तमस्ति। कंसादयः राक्षसाः समाहृताः वर्तन्ते। दैत्यवधः कृतः अस्ति। अतः भवान् पुनः वैकुण्ठं प्रत्यागच्छतु इति प्रार्थनां कुर्वन्ति। भगवान् अपि ओम् अस्तु आगच्छामि इति अङ्गीकृतवान्। परन्तु तत्र यः भक्तः अस्ति, उद्धवः इति भगवतः अत्यन्तं यः पञ्च हायनो मात्रा प्रातराशाय याचितः नैच्छत् तद्रचयन् यस्य सपर्यां बाललीलया। उद्धवः 5 वर्षीयः आसीत्। तदा सः कृष्णपूजां कुर्वन् आसीत्। 5 वर्षीयः सः कृष्णपूजां कुर्वन् आसीत्। माता आगत्य, उद्धवस्य माता आगत्य उद्धवं प्रति वदति, प्रातराशः सिद्धः अस्ति आगच्छतु, ब्रेक्फास्ट् सिद्धः अस्ति आगच्छतु इति पृच्छति। तदापि सः वदति, 5 वर्षीयः बालकः कृष्णपूजायां तस्य तावती अभिरुचिः आसीत्, अहम् एतत् समाप्य एव, पूजां समाप्य एव आगच्छामि, तावत्पर्यन्तं नागच्छामि इति उक्तवान् इति। एतत् सर्वं भागवते अस्ति। तादृश प्रियः भक्तः उद्धवः, सः कृष्णं प्रति गच्छति, पृच्छति च,
भगवन् इदानीं भवान् अवतारकार्यं समापयति इति मया श्रुतमस्ति। समापयतु नाम, परन्तु मम कश्चन प्रश्नः अस्ति। भवान् किमर्थम् एवं पक्षपातं करोति इति पृष्टवान्। कृष्णः पृच्छति, कः पक्षपातः अस्ति? अहम् अवतारकार्यं समापयामि चेत् पक्षपातः कः अस्ति भोः? अरे एतावत्पर्यन्तं वयं सर्वेपि भवतः दर्शनं कृतवन्तः, अस्माकं दृष्टिगोचरः भवान् एतावत्पर्यन्तम् अभूत्। यदिदानीं झटिति अहं भूलोकं परित्यज्य वैकुण्ठलोकं प्रविशामि इति वदति, तर्हि अग्रे जनाः किं वा कुर्युः? भवतः दर्शनेन ते वञ्चिताः भवन्ति खलु। किमर्थम् अस्माकं कृते भवान् दर्शनं दत्तवान्? किमर्थं तान् भवतः दर्शनेन वञ्चितान् करोति? अयं तु पक्षपातः खलु। कृष्णस्य मनसि अपि सत्यम् इति अवगतं। कृष्णोपि सत्यम् इति चिन्तयति। ध्वनिः कुत्र वर्तते? मम कुत्रापि ध्वनिः श्रूयते। नास्ति आचार्य, सम्यक् अस्ति। अस्ति वा? अस्तु, चिन्ता नास्ति। तदा कृष्णस्य मनसि अपि सत्यम् इति भातं। तदा कृष्णः चिन्तयति, अहं वैकुण्ठं गच्छामि चेदपि मम दर्शनेन मम भक्ताः वञ्चिताः न भवेयुः। तदर्थं किं करोमि इति विचिन्त्य सः किं कृतवान् इत्युक्ते, स्वकीयं यद्भवेत् तेजः तच्च भागवते अधात्। तस्मिन् कृष्णदेहे यत् तेजः आसीत् तत् तेजः पुञ्जीकृत्य पिण्डीकृत्य सः किं कृतवान्? श्रीमद्भागवत पुराणे स्वकीयं तेजः निदधाति, स्थापयति। तर्हि श्रीमद्भागवत पुराणम् इत्युक्ते किमपि अक्षरबद्धः सः ग्रन्थः इति अस्माभिः न चिन्तनीयं। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि। श्रीमद्भागवत पुराणं नाम प्रत्यक्षं श्रीकृष्णः एव। भागवत पुराणस्य दर्शनं नाम श्रीकृष्णस्य दर्शनं। परन्तु वयं सर्वे चिन्तयामः, तत्र कवर् पेज् मध्ये कृष्णस्य चित्रं भवति खलु, तत् कृष्णस्य दर्शनम् इति वयं भावयामः। वस्तुगत्या तत् कृष्णस्य दर्शनं न। कृष्णस्य दर्शनं कदा भवति इत्युक्ते, तत्र विद्यमानः एकैकः श्लोकः अस्माभिः पठनीयः, तस्य अवगमनम्, अर्थावगमनं कर्तव्यं। तदा सद्यो हृदि अवरुध्यते, अस्माकं हृदये सः प्रत्यक्षः भवति। श्रीमद्भागवत पुराणस्य अध्ययनं ये कुर्वन्ति, प्रतिदिनं मम कक्षायां तदा तदा अहम् उक्तवान्, प्रतिदिनम् अस्माभिः एको वा श्लोकः श्रीमद्भागवतस्य पठनीयः, तस्य अर्थचिन्तनं कर्तव्यम्। श्लोकं, श्लोकार्धं, श्लोकपादं वा नित्यं भागवतोद्भवः। एकः श्लोकः, एकं श्लोकं पठितुं समयः नास्ति, चिन्ता मास्तु, अर्धश्लोकं पठन्तु। तावत् पठितुमपि अवकाशः नास्ति, चिन्ता मास्तु, श्लोकपादं वा एकं पादं वा पठन्तु। तेन अस्माकं हृदये श्रीकृष्णः गोचरितः भवति इति वदन्ति। तादृशं पुराणम् अस्ति श्रीमद्भागवत महापुराणं। पुराणस्य दशमस्कन्धः इदानीं मया चितः इति कारणेन वदामि। तत्र आरम्भे एवमस्ति, राजा परीक्षित् शुकदेवं पृच्छति, कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमाद्भुतम्। नवमस्कन्धे एतावत्पर्यन्तं तत्र सूर्यवंशे ये राजानः अवतीर्णाः तेषां कथा उक्ता अस्ति। चन्द्रवंशे ये राजानः अवतीर्णाः तेषां कथा उक्ता अस्ति।
परन्तु तस्मिन्नेव सन्दर्भे चन्द्रवंशे अवतीर्णस्य भगवतः श्रीकृष्णस्य कथां वदतु इति प्रार्थयति। अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। भगवान् कृष्णरूपेण यदोः वंशे अवतीर्य याः लीलाः प्रदर्शितवान् ताः अस्मान् अथवा मां प्रति विस्तरेण वदतु इति श्रीकृष्णः प्रार्थयति। किमर्थमित्युक्ते तत्र नवमस्कन्धे रामस्य कथापि वर्तते, परशुरामस्य कथापि वर्तते। अवतारद्वयस्य तत्र वर्णनमस्ति। महर्षेः कपिलस्य वर्णनमस्ति। कपिलः अपि भगवतः अवतारः इति जानन्ति। तर्हि तत्र न पृष्टवान्। यदा कृष्णः इति आगतं तदा सः प्रष्टुम् आरभते, का विशेष प्रीतिः श्रीकृष्णे इत्युक्ते सः वदति, अत्र राजा परीक्षित् गंगायाः नद्याः तीरे उपविश्य श्रीमद्भागवतं शृणोति इत्यस्य कारणं भगवान् श्रीकृष्णः। द्रौण्यस्त्र विप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोप कुक्षिङ्गत आत्तचक्रः मातुश्च मे यः शरणं गतायाः। यदा कौरव पाण्डवानां मध्ये युद्धं समाप्तं तदा दुर्योधनः आसन्नमरणः आसीत्, मरणस्य समीपे आसीत्। तदा तस्य मित्रम् अश्वत्थामा समीपे गच्छति। मया अद्य अधुना किं कर्तव्यम् इति अश्वत्थामा पृच्छति। तदापि दुष्टः दुर्योधनः वदति, पाण्डवानां वंशः लुप्तः भवेत्। भवान् यत्किञ्चित् वा करोतु नाम, परन्तु पाण्डवानां वंशः लुप्तः भवेत्। तदा एव सः उपपाण्डवानां हत्यां कृतवान्। स्वपतां शिरांसि उपपाण्डवाः नाम पाण्डवानां पुत्राः सुप्ताः आसन्, सुप्तानां शिरांसि सः कृतवान्। तादृशं घोरम् अपराधम् अश्वत्थामा करोति। तदनन्तरं किं वा कर्तव्यं? पाण्डवानां वंशः लुप्तः कथं वा मया कर्तुं शक्यते? इदानीम् एकः एव गर्भः अवशिष्टः अस्ति, उत्तरायाः गर्भः। तर्हि तदुपरि अपि तस्य अश्वत्थाम्नः अस्त्रप्रयोगः जातः। ब्रह्मास्त्रं स्वीकृतवान्। ब्रह्मास्त्रं स्वीकृत्य गर्भे विद्यमानस्य शिशोः उपरि तस्य प्रयोगं कर्तुम् आरभते। ब्रह्मास्त्रम् आगच्छदस्ति। तस्मिन् सन्दर्भे उत्तरात् तत् अस्त्रं पश्यति। इदानीं शिशुः अस्ति गर्भे, गर्भे विद्यमानस्य शिशोः रक्षणं को वा कर्तुं समर्थः अस्ति इति सा चिन्तयति। बहवः योद्धारः सन्ति। तत्र अस्ति धर्मराजः, भीमसेनः, अर्जुनः, नकुलः, सहदेवः। पतिस्तु मृतः अस्ति उत्तरायाः, परन्तु एते सर्वेपि सन्ति, वस्तुगत्या रक्षितुं सन्ति। परन्तु यदि बहिः कोऽपि जनः अस्ति, कोऽपि मनुष्यः अस्ति, तं रक्षितुम् एते सर्वेपि समर्थाः। यत्र मनुष्यप्रभावः न प्रवेष्टुमर्हति तादृशे सूक्ष्मातिसूक्ष्मे गर्भे अयं शिशुः अस्ति। तादृशस्थले विद्यमानस्य शिशोः रक्षणं कथं वा भवितुमर्हति इति उत्तरा चिन्तयति। तत्रैव श्रीकृष्णः वर्तते, तत्रैव आसीत् कृष्णः। भगवान् नास्ति चेदपि यदा अस्माकं दृष्टिगोचरः नास्ति, न भवति, तस्मिन्नपि सन्दर्भे वयं यदि प्रार्थयामहे भगवान् आगत्य अस्मान् रक्षति। उदाहरणार्थमस्ति द्रौपदी। तत्र भगवान् श्रीकृष्णः नासीत्,
यत्र तस्याः वस्त्रापहरणं भवति स्म तस्मिन् सन्दर्भे साक्षात् कृष्णः दृष्टिगोचरः न आसीत्। तस्मिन् सन्दर्भे सा द्रौपदी कृष्णं स्मृतवती। भगवान् आगत्य तस्याः मानरक्षणं। तर्हि इदानीं प्राणरक्षणं, शिशोः प्राणरक्षणम् उत्तरा चिन्तितवती, एतं विहाय अन्यः कोऽपि अस्ति इति विचिन्त्य कृष्णं प्रार्थयते, पाहि पाहि महायोगिन् देवदेव जगत्पते, नान्यं त्वदभयं पश्ये यत्र मृत्युः परस्परम्, अभिद्रावति मामीश शरस्तप्ताय सो विभो, कामं दहतु मां नाथ मामे गर्भो निपात्यताम्। सा वदति, कामं दहतु मां नाथ, एतद् ब्रह्मास्त्रं तप्त अयः इव आगच्छति, तस्य स्पर्शनेन अहं मृता भवामि चेदपि मम चिन्ता नास्ति, मामे गर्भो निपात्यत। मम गर्भे यः शिशुः वर्तते तस्य शिशोः कापि हानिः न भवेत् इति भगवान् श्रीकृष्णः आगत्य सुदर्शनेन स्वास्त्रेण सुदर्शनास्त्रं प्रयुज्य गर्भे विद्यमानस्य शिशोः रक्षणं कृतवान्। तदर्थमेव वदति, द्रौण्यस्त्र विप्लुष्टमिदं मदङ्गं, मदङ्गं मम शरीरं द्रौणेः अस्त्रेण, अश्वत्थाम्नः अस्त्रेण लुप्तप्रायमासीत्, नष्टप्रायमासीत्। तदेकमेव आसीत्, सन्तानबीजं कुरु पाण्डवान्। कौरवाः भवन्तु पाण्डवाः भवन्तु, तेषां सर्वेषां बीजम् इत्युक्ते अयम् एकः एव गर्भः अस्ति। तादृशस्य शिशोः रक्षणं जुगोप कुक्षिं गतः अत्तचक्रः, कुक्षिं प्रविश्य गर्भं प्रविश्य तत्र विद्यमानं शिशुं रक्षेत्। एकवारं चिन्तयामः, कापि गर्भिणी अस्ति अस्माकं परिवारे, तदा वयं तस्याः क्षेमसमाचारं पृच्छामः, कथमस्ति, चेकअप इत्यादिकं सम्यक् चलति वा। परन्तु कदाचिदपि वयं न पृच्छामः, भवती कियद्वारं प्रतिदिनं भगवतः स्मरणं करोति, किमपि विष्णुसहस्रनाम इत्यादिकं पारायणं करोति वा, किमपि स्तोत्रं जपति वा, न पृच्छामः। अस्माकं धैर्यमस्ति, मम वैद्यः अस्ति, अरे प्रतिमासं तस्यैव समीपे गच्छामः, तस्यैव वैद्यस्य समीपे गच्छामः। यदा अन्तिमः क्षणः आगच्छति सः एव भीषयति अस्मान्, ओ किमपि जातमस्ति, उल्टा अस्ति, पल्टा अस्ति, तत् किमपि जलं पीतमस्ति शिशुः। एकवारमपि वयं न चिन्तयामः, गर्भे विद्यमानस्य शिशोः रक्षकः वैद्यः न, भवरोगवैद्यः भगवान् श्रीकृष्णः, सः एव अस्मान् रक्षति। स रक्षिता रक्षति यो हि गर्भे। यः विश्वासः उत्तरायाः आसीत्, यः विश्वासः द्रौपद्याः आसीत्, द्रौपद्याः विश्वासविषये अस्माकम् आश्चर्यं जायते। द्रौपद्याः पुरतः पञ्चपतयः उपविष्टाः। एषा तु स्वमानरक्षणार्थं वस्त्रग्रन्थौ 5 अङ्गुलीः स्थापयित्वा तिष्ठति। मम मानं सुरक्षितं भवेत्, मम मानं सुरक्षितं भवेत्। कदाचित् तस्याः मनसि इयं भावना आगता, अरे मम पुरतः 5 पतयः वर्तन्ते, एते किमपि कर्तुं न शक्ताः, किं मम 5 अङ्गुल्यः मम मानं रक्षयन्ति? यदि रक्षयति, यदि मां रक्षति, भगवान् एव रक्षति इति विचिन्त्य करद्वयमपि वस्त्रात् परित्यज्य करद्वयं मुद्रीकृत्य प्रणामाञ्जलिं कृत्वा भगवन्तं सा अर्थयते, मम देहि करावलम्बम्। तस्मिन् सन्दर्भे भगवान् अक्षयाम्बरं ददाति। वयं सर्वे जानीमः, विश्वासः, भगवति विश्वासः,
तदर्थमेव भगवान् जुगोप कुक्षिङ्गत आत्तचक्रः गतः सन् जुगोप गर्भे प्रविश्य उदरं प्रविश्य सः मातुश्च मे यः शरणं गतायाः तादृशस्य भगवतः विषये कथां वदतु। वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च माया मनुष्यस्य वदस्व विद्वन्। माया मनुष्यः वस्तुतः मनुष्यः इति भाति। यथा अस्माकं शरीरमस्ति तस्यापि प्रायः शरीरं भवति, परन्तु सः माया मनुष्यः, अतः तस्य चरित्राणि वदस्व इति पृच्छते। वस्तुगत्या वदस्व कथम् अयं प्रयोगः साधुः भवति? वदधातुः परस्मैपदी अस्ति। वदस्व एतादृशाः प्रयोगाः भूरिशः वर्तन्ते श्रीमद्भागवतपुराणे। उपसर्गः कुत्रचित् भवति, क्रियापदं कुत्रचित् भवति। क्रियापदं परस्मैपदी वस्तुतः अस्ति, आत्मनेपदिनी भवति। एतादृशाः विचित्राः प्रयोगाः पुराणेषु न भवितुमर्हन्ति। एतादृशाः विचित्राः प्रयोगाः वेदे केवलं भवितुमर्हन्ति। तादृशान् आधुनिक व्याकरण विरुद्धान् बहून् प्रयोगान् वयं भागवतपुराणे पश्यामः। किं वा कारणं भवितुमर्हति? किमर्थम् एवं विचित्रान् प्रयोगान् अस्माकं पुराणेषु एते कुर्वन्ति? विशिष्य श्रीमद्भागवतपुराणे किमर्थं कुर्वन्ति? कारणम् उक्तमस्ति, पुराणं ब्रह्म संहितम् इति। ब्रह्म संहितं, संहितं नाम समानं, ब्रह्म नाम वेदः। एतत् पुराणं वेदसमानमस्ति, वेदतुल्यमस्ति। श्रीमद्भागवतपुराणं वेदतुल्यमस्ति इति कारणेन वैदिकाः बहवः प्रयोगाः अत्र दृश्यन्ते। तदर्थमेव मङ्गलपद्ये सत्यं परं धीमहि इति उक्तम्। वस्तुतः धीमहि इति प्रयोगः ध्यायेम इति प्रयोगः भवेत्। सामान्य लौकिक संस्कृते वयं पश्यामश्चेत् ध्यायेम, तत्र धीमहि इत्यस्ति। किमर्थम्? अयं वैदिकः प्रयोगः। भर्गो देवस्य धीमहि इति गायत्र्याः उद्धृतम् एतत् पदमस्ति। अनेन व्यासः अस्मान् स्फुटतया बोधयति, एतत् पुराणं साधारणं पुराणम् इति मा चिन्तयन्तु, ब्रह्म संहितमस्ति, वेदतुल्यमस्ति। तथापि अस्माकं व्याख्यानकाराः भवन्ति खलु, ते कानिचन सूत्राणि प्रदर्शयन्ति। एकं सूत्रमस्ति, तदाधारेण भवति, आत्मनेपदी भवन्ति। चिन्ता मास्तु, वयं तत्र न गच्छामः। परन्तु मम विशेषः अस्ति, कस्मिंश्चन व्याख्याने एवमपि कृतमस्ति, वद स्वविद्वन् इति पदच्छेदं कुर्वन्ति। वदस्व विद्वन् इति अस्ति, तत्र पदच्छेदः कथं? वद स्वविद्वन्। स्व नाम आत्मा, स्वशब्दस्य बहवः अर्थाः, चत्वारः अर्थाः सन्ति। तत्र एकः अर्थः आत्मा इत्यपि एकः अर्थः अस्ति। तर्हि आत्मज्ञानिन् इति सम्बोधनं। हे स्वविद्वन् शुकदेवा आत्मज्ञानिन् वद इति प्रयोगः सुष्ठु सङ्गच्छते। एवं पृष्टः शुकदेवः वदति, अत्यन्तं सन्तोषम् अनुभवति सः। वासुदेव कथा प्रश्नः पुरुषान् त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतॄन् तत्पाद सलिलं यथा। वासुदेव कथा प्रश्नः, भगवतः विषये यः कश्चन प्रश्नः क्रियते चेत् तेन प्रश्नेन समयः व्यर्थः भवति इति कदाचिदपि न चिन्तनीयम्। कोऽपि पृच्छति खलु, कक्षायां कोऽपि पृच्छति चेत् अयो टैम् वेस्ट् भवति, किमपि पृष्टवानयम् इति वयं चिन्तयामः। परन्तु भगवतः विषये यदि कश्चन प्रश्नः भवति, सः प्रश्नः पुरुषान् त्रीन् पुनातिः, त्रिविधान् पुरुषान् पूतान् करोति।
वक्तारं पृच्छकं श्रोतॄन्। यः वक्ता अस्ति, किमर्थम् अहं स्वेच्छया भागवतं वदामि इति चिन्तितवान् इत्युक्ते, यः वदति सः पूतः भवति। अस्माकं जीवने कथं वा कियतः वा दोषान् वयं कृतवन्तः वयं न जानीमः, कति वा पापानि वयं कृतवन्तः वयं न जानीमः। यदि ज्ञातं श्रीमद्भागवतपुराणं किञ्चित् वदामि तर्हि मम पापानि परिहृतानि भवन्ति। पृच्छकं, यः पृच्छति, एवं श्रोत्रो, ये श्रोतारः सन्ति तेषामपि पापानि अनेन परिहृतानि भवन्ति। तत्रापि भागवतस्य श्लोकाः अस्माकं श्रवणविवरेण अन्तः गच्छेयुः। केवलं कथा कदाचिदपि वक्तुं शक्यते, परन्तु विशिष्य अहं तु श्लोकान् वदामि। किमर्थमित्युक्ते मम वाण्याः अपेक्षया वेदव्यासस्य वाणी अस्माकं हृदये गच्छेत्, तदा एव तस्याः वाण्याः पापपरिहारशक्तिः अस्ति। तत्पादसलिलं यथा, तत्पादसलिलं, विष्णोः पादसलिलं नाम गङ्गा। गङ्गायाः अपि माहात्म्यम् एतावदेव अस्ति। गङ्गायाः विषये वयं यत्र कुत्रापि गत्वा पृच्छामः गङ्गा कुत्र अस्ति, गङ्गा नदी कुत्र अस्ति, अत्र अस्मिन् ग्रामे गङ्गा नदी प्रवहति इति अस्माभिः श्रुतं, कुत्र अस्ति गङ्गा नदी? काशीं गच्छामः, गङ्गा नदी कुत्र अस्ति इति पृच्छामश्चेदपि अस्माकं पापस्य परिहारः भवति। उत्तरं यः वदति, अस्ति घाट् गच्छतु, तत्र गच्छतु, अत्र गच्छतु इति कोऽपि वदति खलु, तस्यापि पुण्यमस्ति। यः वक्ता, यः श्रोता, यः पृच्छकः यथा गंगा पावयति तद्वत् श्रीमद्भागवतम् अथवा भगवतः कथाः अस्मान् पावयन्ति। सर्वत्र आहत्य श्रीमद्भागवते अहं दृष्टवान्, बहुवारं राजा परीक्षितं, शुकदेवः परीक्षिद्राजं बहुवारं प्रशंसति। किमर्थं प्रशंसति इत्युक्ते, भवान् उत्तमं प्रश्नं पृष्टवान् इति प्रशंसति। आरम्भे एव वयं तत्र यदा शुकदेवः आगच्छति तदा परीक्षित् पृच्छति, मम मरणसमयः आसन्नः अस्ति, अस्मिन् समये किं कर्तव्यं? यत् श्रोतव्यम् अथो जप्यं, यत् कर्तव्यं द्रुहि प्रभो स्मर्तव्यं, भजनीयं वा गुरुः यद्वा विपर्ययं, किं कर्तव्यम् इति वदतु। जपः करणीयः वा, ध्यानं करणीयं वा, मरणसमये किं कर्तव्यम् अस्माभिः? एतावत् तर्हि कुतूहलेन परीक्षितु इदानीं पृच्छन् अस्ति। तत्र शुकदेवस्य वचनम् एवं भवति, तत्र उत्तरं सः न ददाति, प्रथमं प्रशंसां करोति। वरीयानेश ते प्रश्नः, उत्तमः प्रश्नः भवता पृष्टः। नाम लोके अथवा अस्माकं शास्त्रप्रपञ्चे प्रश्नस्य एकं महत्त्वमस्ति। ज्ञानिनः सर्वदा किमपि न वदन्ति, यः कोऽपि पृच्छति चेदेव वक्तव्यमिति तेषां नियमः अस्ति। यदि प्रश्नः नास्ति उत्तरं नास्ति। अतः प्रथमम् अस्माभिः प्रश्नः कर्तव्यः, जिज्ञासया न तु जिगीषया। अहं मम गुरुं जेष्यामि इति इच्छा मास्तु, अहं ज्ञातुम् इच्छामि इति जिज्ञासया यदि प्रश्नः भवति तर्हि उत्तमः प्रश्नः भवति। अस्माकं गृहेपि छात्राः वा अथवा बालकाः वा यं कञ्चन प्रश्नं पृच्छन्ति चेत् प्रथमं किं कर्तव्यम् अस्माभिः इत्युक्ते, इदानीं समयः नास्ति, किमर्थं पृच्छति, किमर्थम् एवं विचित्रान् प्रश्नान् पृच्छति, एवं न वक्तव्यं। किं वक्तव्यम्? उत्तमः प्रश्नः भवता पृष्टः, एतादृशान् प्रश्नान् भूरिशः पुनः पृच्छतु। कदा अस्माकं समस्या भवति इत्युक्ते, किमर्थम् अस्माकं समस्या भवति, कोऽपि पृच्छति चेत् अस्माकं समस्या का भवति इत्युक्ते, वयम् उत्तरं न जानीमः इति समस्या भवति। वक्तुम् उत्तरं वयं न जानीमः खलु, अतः अस्माकं तत्र
समस्या अस्ति। न जानीमश्चेत् किं जातम्, अहं न जानामि, अनन्तरं शक्यते। अतः प्रश्नः यदा उत्तमः भवति, उत्तरमपि तादृशमेव उत्तमं भवति। तदर्थं कृष्णस्य कथां वक्तुम् आरभते शुकदेवः। भूमिः तृप्त नृपव्याज दैत्यानीकशतायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ। भूदेवी, मम भारः अधिकः जातः, भारः निष्कासनीयः, मम भारः ऊनीकर्तव्यः इति विज्ञाय चतुर्मुखं शरणं गच्छति इति अस्ति। वस्तुगत्या हास्यरूपेण वक्तव्यं चेत् भूदेवी अधुना काले गच्छेत्, कलियुगे अधुना काले गच्छेत्। किमर्थम् इत्युक्ते सर्वत्र अपार्ट्मेण्ट्स् सन्ति, यत्र कुत्रापि पश्यामश्चेत् अपार्ट्मेण्ट्स् एव दृश्यन्ते। कियान् भारः अस्ति, तर्हि अयं भारः, मम यः भारः वर्तते सः भारः निष्कासनीयः इति इदानीं वस्तुगत्या सा गच्छेत्, परन्तु इदानीं सा न गच्छति। तदा सा गतवती, द्वापरयुगे सा गतवती। किमर्थम् इत्युक्ते बहवः दैत्याः तत्र उत्पन्नाः आसन्, बहवः दैत्याः तस्मिन् साले उत्पन्नाः आसन्। स्त्रीणां भारः कदा भवति इति कश्चन कविः वदति। वस्तुगत्या स्त्रीणां भारः कदा भवति, बहवः अतिथयः आगच्छन्ति चेदपि ते भारः इति न चिन्तयन्ति, महान् भारः इति महिलाः न चिन्तयन्ति। कदा भारः भवति, यः कोऽपि आगत्य आतिथ्यं सर्वं स्वीकृत्य यदि स्वपतिमेव निन्दति खलु तदा महान् भारः, क्रोधः आगच्छति। एते सर्वेपि दैत्याः अत्र भूमौ उत्पन्नाः, भूमेः सकाशात् उपकारमपि प्राप्तवन्तः। वयमपि तत्रैव अन्तर्भूताः, वयमपि तथैव स्मः खलु। भूम्याः सकाशात् यः उपकारः प्राप्तव्यः सः सर्वोपि उपकारः स्वीक्रियते। पुनः तत्रैव तत्र हानिः अपि भूमेः कृते एव क्रियते। अस्माकं भारं भूदेवी सहते। किमर्थं? प्रातः उत्थाय अहं प्रार्थयते, समुद्रवसने देवी पर्वतस्तनमण्डिते विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। तर्हि सा भूदेवी अस्ति विष्णुपत्नी। विष्णुपत्नी सा अस्ति। तस्याः उपकारं स्वीकृत्य यदि स्वपतेः विषये, विष्णोः विषये कोऽपि अपराधं करोति, विष्णुं निन्दति, सा कदाचिदपि न सहते। अतः तादृशाः दैत्याः मम भाराः सन्ति इति कारणेन तेषां भारः निष्कासनीयः। अतः सा किं कृतवती? गौर्भूत्वा शुरुमुखी खिन्ना। सा गौर्भूत्वा गोः रूपं स्वीकृत्य, किमर्थं? भूदेवी जानाति सः इदानीम् अवतरति, केन रूपेण अवतरति? गोपालकरूपेणैव अवतरति इति सा जानाति। इति कारणेन प्रथममेव गोः रूपं स्वीकृत्य सा गतवती। तदनन्तरं सर्वे देवाः, चतुर्मुखादयः सर्वेपि भगवतः क्षीरसमुद्रे शयानस्य भगवतः समीपं गतवन्तः, भगवतः प्रार्थनां कृतवन्तः। भगवान् अपि अहं देवक्याः अष्टमे गर्भे अवतरिष्यामि इति प्रतिज्ञां स्वीकृतवान्। तदनन्तरं भगवान् इदानीम् अवतरति। इदानीं देवकी वसुदेवः च कारागृहे वसतः। कारागृहे वसुदेवः पश्यति, पूर्वमपि सा गर्भिणी आसीत्,
एतावत्पर्यन्तं सा 7 वारं गर्भिणी आसीत्। 6 पुत्राः उत्पन्नाः, तान् सर्वानपि कंसः मारितवान्। 7मः गर्भः सः मध्ये एव नष्टः अभवत्, परन्तु स एव गर्भः अग्रे गत्वा रोहिण्याः उदरे पुनः वर्धितः, स एव अग्रे बलरामरूपेण अवतरति। इदानीम् 8मः गर्भः। तर्हि प्रतिगर्भं देवकीं सः पश्यन् अस्ति वसुदेवः, परन्तु इदानीं तस्याः मुखे काचित् विचित्रा कान्तिः, अद्भुता कान्तिः दृश्यते। सा देवकी सर्वजगन्निवास निवासभूता नितरां नरेजे, भोगे भोजेन्द्र गेहे अग्निशिखे वरुद्धा सरस्वती ज्ञानखले यथा सती। भगवान् तस्याः गर्भे सन्निहितः इति कारणेन तत्र सर्वेपि देवाः आगत्य भगवतः स्तुतिं कुर्वन्ति। तत् प्रकरणमस्ति गर्भस्तुतिः इति तत् प्रकरणमस्ति। ब्रह्मा भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः सार्कं गीर्भिर्वृषणमैडयन् भगवतः स्तोत्रं कुर्वन्ति। कथं स्तोत्रं कुर्वन्ति सर्वेपि? सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। अनुप्रास अलङ्कारस्य अत्यद्भुतम् उदाहरणं। सर्वत्र सत्य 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 इति शब्दः बहुवारम् आगच्छति। भवतु, अस्य अर्थः विस्तृतः वर्तते, तत्र अहं न गच्छामि, परन्तु अयं भागः सर्वैरपि गर्भिणीभिः पठनीयः। गर्भस्तुतिः इति श्रीमद्भागवतस्य 10मस्कन्धस्य 2 अध्यायः वर्तते। वयं तु न पठितवन्तः, वयं न ज्ञातवन्तः, परन्तु अग्रे या कापि गर्भिणी भवति तस्याः गर्भस्य रक्षणार्थम् एतत् स्तोत्रं पठनीयमिति अस्माकं ज्येष्ठाः परम्परया वदन्ति। इति कारणेन गर्भस्तुतिः किमर्थमित्युक्ते गर्भे विद्यमानस्य भगवतः स्वरूपम् एते सर्वेपि तत्र स्तुवन्ति इति तत्र कारणम्। शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेताः न भवाय कल्पते। वयं सर्वेपि अस्माकं दैनन्दिनक्रियाः कुर्वन्तः भवामः, परन्तु तेषु तेषु सन्दर्भेषु अहं निद्रायाः उत्तिष्ठामि, उत्थान अनन्तरं मम दैनन्दिनकार्यं करोमि, स्नानं करोमि, अनन्तरं भोजनं करोमि। एतत् न कर्तव्यमिति कोऽपि न वदति, परन्तु तस्मिन् सन्दर्भेपि निरन्तरं भगवतः कथानां श्रवणम् अथवा उच्चारणम्। अस्माकं प्राचीनाः एतत् सर्वं कुर्वन्ति स्म। प्रातः उत्तिष्ठन्ति चेत् तत्र गजेन्द्रमोक्षकथनं, तत्र स्तोत्राणि, पद्यानि, तत्र प्राकृतभाषायां तेलुगु कन्नड तमिळ् इत्यादि भाषासु लिखितानि पद्यानि वा भवन्तु, आहत्य संस्कृतभाषया लिखितानि पद्यानि वा भवन्तु, ते सर्वेपि स्मरन्ति स्म। सर्वेपि उत्थाय करदर्शनं, प्रभाते करदर्शनम् इति करदर्शनं कुर्वन्ति स्म। इदानीं वयमपि पूर्वं कुर्वन्तः स्म खलु। इदानीं वयं न कुर्मः, वयं करं न कुर्मः, करे विद्यमानं मोबैल् पश्यामः तावदेव। प्रातः उत्थान अनन्तरं झटिति कस्य दर्शनं भवति इत्युक्ते मोबैल् तस्य दर्शनं भवति। प्रभाते करस्थदर्शनं, करदर्शनं न करस्थदर्शनम्। अतः अस्माकं दैनन्दिनजीवने गृणन् शृण्वन् गृणन्, गृणन् नाम उच्चारणम्, उच्चारयन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु स्वकीय दैनन्दिनक्रियाः कुर्वन्तु, नाम चिन्ता नास्ति, परन्तु
तेषु प्रसंगेषु यदि भगवतः चिन्तनं, भगवतः स्मरणं, भगवतः ध्यानं, भगवतः नामोच्चारणं भवति, तेन कारणेन भगवतः पादकवलयोः यः स्वमनः स्थापयति न भवाय कल्पते, पुनः इमं संसारं प्रति सः न आगच्छति। अयमेव उपकारः अस्ति श्रीमद्भागवत श्रवणस्य। निरन्तरम् अस्माकं जीवने भगवतः स्मरणं भवेत् इति। तस्मिन् सन्दर्भे यदा 9 मासाः अपि अतीताः, निशीथे तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद् यथा प्राच्यां दिशीन्दुरिव पुष्कलः। यथा प्राच्यां दिशि चन्द्रः उदयते तद्वत् देवक्याः उदरे भगवान् आविष्टः सन् पुनः तदा अवतीर्णः भवति। उत्पद्यते जायते इति अहं न वदामि, अवतीर्णः भवति। किमर्थम् अयमेव शब्दः उपयोक्तव्यः इत्युक्ते, कथमासीत् सः? शिशुरूपेण सः न आसीत्। यदा भगवान् कृष्णः अवतीर्णः, सर्वे जानन्ति सः शिशुः आसीत्। शिशुः न आसीत् सः। भागवतमे वर्णयति सः कथमासीत्। वसुदेवः स्वपुत्रं पश्यति, स्वपुत्रः तस्य पुत्रः कथमासीत्। तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदाद्युदायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगम्। प्रातः उत्थाय अयं श्लोकः सर्वैरपि पठनीयः। तमद्भुतं बालकमम्बुजेक्षणम्। अद्भुतः आसीत्, शिशुः न आसीत्। परन्तु बालकः इति वदन्ति। किमर्थं वदन्ति इति अग्रे पश्यामः। 4 भुजाः आसन्। एकैकस्मिन्नपि भुजे एकैकम् आयुधं सः धृतवान्। कण्ठे श्रीवत्स, तस्य वक्षसि श्रीवत्स चिह्नमासीत्। तस्य कण्ठे कौस्तुभमणिः आसीत्। पीताम्बरं धृतवान् आसीत्। तादृशं पुत्रं वसुदेवः पश्यति, शिशुं न पश्यति, अद्भुतमेव पुत्रं पश्यति। तर्हि किमर्थं बालकः इति उक्तवन्तः? बालकः इति किमर्थम् उक्तवन्तः इति प्रश्नः। किमर्थं बालकः नाम, बालकः इत्युक्ते शिशुः इति कारणेन बालकः इति न उक्तवन्तः। कः नाम चतुर्मुखः। कः इत्यस्य अर्थः चतुर्मुखः। चतुर्मुखः यस्य बालः अस्ति सः बालकः। चतुर्मुखस्य पिता अस्ति सः। कः नाम चतुर्मुखः, यस्य बालः अस्ति, कृष्णस्य बालः अस्ति इति कारणेन तस्य बालकः इति व्यवहारः। अथवा कं नाम सुखम् इत्यर्थः। बालानां, गोपबालानां सुखं येन भवति सः बालकः भवति। सुखं येन प्राप्यते, अग्रे नवनीतापहरणानि वा भवन्तु, क्षीरापहरणानि वा भवन्तु, तादृशानि कार्याणि सः कृतवान् इति कारणेन तादृशकार्याणि कृत्वा गोपबालानां कृते सुखं दत्तवान् इति कारणेन सः बालकः अस्ति। अथवा बालाः नाम अज्ञाः जनाः, अज्ञानां जनानां कृते अयं बालः इति वदति। अज्ञानामपि जनानां, मूर्खाणामपि जनानां कृते यस्य नाम्नः उच्चारणेन मोक्षसुखं लभ्यते सः अस्ति बालकः। बालानाम्, अज्ञजनानां कं नाम मोक्षसुखं यस्य नाम्नः उच्चारणेन भवति सः भवति बालकः। अयं शिशुः अस्ति इति कारणेन बालकः न। अथवा बाल नाम वाल इत्यर्थः। वाल नाम रोमाणि। यस्य रोमसु ब्रह्माण्डानि निलीनानि वर्तन्ते सः भवति बालकः। तस्य एकैकस्मिन्नपि रोमणि ब्रह्माण्डः निर्गतः अस्ति, अन्तर्गतः अस्ति।
इति कारणेन सः बालकः अस्ति। अथवा बहवः एवं रीत्या अर्थाः तत्र व्याख्यानेषु उक्ताः सन्ति। बालः नाम लक्ष्मणः इत्यर्थः। तत्र एकस्मिन् कोशे बालशब्दस्य लक्ष्मणः इत्यपि अर्थः उक्तः वर्तते। बालः अक्ष्मे अक्षे लक्ष्मणे शिशौ। यथा बालः इति शब्दस्य शिशुः इति अर्थः वर्तते, लक्ष्मणः इत्यपि अर्थः वर्तते। रामावतारे लक्ष्मणः महतीं सेवां कृतवान्। तेन कारणेन सः रामस्य अनुग्रहेण कं सुखं प्राप्तवान् इति कारणेन सः बालकः अस्ति। अथवा यः के बालः भूत्वा तिष्ठति सः बालकः। कं नाम अत्र जलं, प्रलयकालीनं जलं। प्रलयकालीने जले, के नाम प्रलयकालीने जले यः बालः भूत्वा वर्तते सः बालकः। वटस्य पत्रस्य पुटेशयानं बालं मुकुन्दं मनसा स्मरामि वदामः खलु। सः वटपत्रे जले कं नाम प्रलयकालीनं जलं, प्रलयकालीने जले वटपत्रे बालः भूत्वा स्वकीयाम् एव अङ्गुलीं स्व आस्ये स्ववदने करारविन्देन नखारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटेशयानं बालं मुकुन्दं मनसा स्मरामि। सः किमर्थं तथा स्थापयति इति कोऽपि न जानाति। किमर्थं सः तथा स्थापितवान्? सर्वे शिशवः तथा कुर्वन्ति, सर्वे शिशवः तथा कुर्वन्ति खलु। परन्तु किमर्थं कृष्णः देवः सन् किमर्थं स्व अङ्गुलीम् एव स्व मुखे निक्षिपति इत्युक्ते, एकः कविः वदति, वयं सर्वेपि प्रतिदिनं कर्माणि कुर्मः, नित्या नैमित्तिकः काम्य कर्माणि कुर्मः। कृत्वा अन्ते किं कुर्मः? तानि सर्वाण्यपि कर्माणि परमेश्वार्पणमस्तु इति वा कृष्णार्पणमस्तु इति वा भगवतः पादारविन्दयोः समर्पयामः। परन्तु अस्माभिः समर्पितं कर्म सः कदापि तस्य कर्मणः रुचिं स्वीकृतवान् वा? मया समर्पितं कर्म कथमस्ति इति सः जानाति वा? तस्य रुचिं जानाति वा? न जानीमः। पुस्तकत्या सः किमर्थमित्युक्ते सः अत्यन्तं बिज़ी मैन् अस्ति। अस्माकं कृते एकमेव कार्यम्, एकः एव कुटुम्बः। वयं तु एवं व्यस्ताः वर्तामहे। यदि भगवान् जगदेक कुटुम्बी अस्ति, तस्य कियन्ति वा कार्याणि भवन्ति? सः कथं वा व्यस्तः स्यात्? वस्तुतः वदामः, तस्य समयः एव नास्ति। अस्माभिः कर्म समर्प्यते, केवलं वयं कर्माणि समर्पयामः प्रतिदिनं, तस्य तु अवकाशः एव नास्ति। सः अत्यन्तं व्यस्तः। इति कारणेन इदानीं प्रलयकालीने जले सः सुप्तः खलु। इदानीं किमपि कार्यं नास्ति, सृष्टिः इदानीमपि न आरब्धा। इति कारणेन सः अत्यन्तम् इदानीं तस्य किमपि कार्यं नास्ति इति कारणेन अङ्गुलीं स्वमुखे न्यस्य इदानीं सः रुचिं पश्यन् अस्ति। केन केन समर्पितं कर्म कियत् स्वादिष्टमस्ति, तदनुसारेण तेषां कर्मणां फलम् अहं ददामि इति कारणेन सः स्व नखारविन्दं मुखारविन्दे विनिवेशयति। अन्यः कविः वर्णयति, अन्यः कविः वदति, नाम किमपि अद्भुतं कुर्मश्चेत् वयं तथा कुर्मः। भवन्तः प्रायः दृष्टवन्तः स्युः, यत्र कुत्रापि क्रीडा प्रचलति इति चिन्तयन्, क्रिकेट्, तत्र सः जयं प्राप्नोति, तस्य कृते एकं कप् दीयते। यः नायकः वर्तते तस्य कृते एकं कप् दीयते।
तत् कप् एवं स्वीकरोति, तस्य सः तत् चुम्बति, तस्मिन् सन्दर्भे चुम्बनं करोति, सर्वेपि एवं कुर्वन्ति। क्रिकेट् वा भवतु, फुट्बाल् वा भवतु, भवन्तः यस्यां कस्याञ्चन क्रीडायामपि पश्यन्तु नाम, तत्र जयं यः प्राप्नोति तस्य कृते एकं कप् दीयते, सः किं करोति, तस्य कृते चुम्बनं करोति। कृष्णः अपि एवमेव कुर्वन् अस्ति। एवं कर्तुं किमपि साधनं करणीयं खलु, किमपि साधितं चेत् तथा कर्तव्यं भवति। सः जयं प्राप्तवान्, सः साधितवान् इति कारणेन सः चुम्बति। कृष्णः किं कृतवान् इत्युक्ते कृष्णः वदति, अरे मम नखः अत्यन्तम् उत्तमः नखः अस्ति। किमर्थमित्युक्ते यदा सः वामनरूपेण बलिचक्रवर्तेनः सकाशम् आगच्छति, तदनन्तरं त्रिविक्रमः भवति, एकेन पादेन भूमौ विद्यमानान् सर्वान् लोकान् सः परिमाति, द्वितीयेन पादेन सः उपरितनान् लोकान् परिमाति। तस्मिन् सन्दर्भे किं जातं, तस्य पादस्य नखः ब्रह्माण्डखट्पटं स्पृशति, तदा नखस्य किमपि न जातं, तस्मात् भिन्नात् ब्रह्माण्डखर्पटात् अन्तः गंगा प्रविष्टवती। तर्हि समग्रस्य लोकस्य कृते मम नखः गंगां दत्तवान् इति कारणेन प्रपञ्चे मम नखः अत्यन्तम् अद्भुतः नखः इति कृत्वा तं नखं सः चुम्बन् सर्वान् प्रति प्रदर्शयति, मम नखः सर्वविलक्षणः नखः अस्ति। एवं रीत्या सः बालकः अस्ति। किमर्थं, के बालः तिष्ठति, के नाम प्रलयकाले बालकरूपेण सः तिष्ठति इति कारणेन सः बालकः भवति। बालयति इति बालकः, बालयति नाम चालयति, प्रेरयति। कान् प्रेरयति, सर्वान् सः एव प्रेरयति खलु। सूर्यः प्रतिदिनम् उदयते, भवन्तः दृष्टवन्तः वा, एकस्मिन्नपि दिने सूर्यः CL स्वीकृतवान् अथवा EL स्वीकृतवान्, सः OOD स्वीकृतवान्, किमपि नास्ति, प्रतिदिनम् आगच्छति। तस्य बोरिङ्ग् इत्येव नास्ति, प्रतिदिनं सूर्यः आगच्छति। किमर्थम् आगच्छति, अरे मम बास् अस्ति, सः मां तर्जयति, सः मां निन्दति यदि अहं न गच्छामि इति कारणेन। भीषास्माद्वातः पवते भीषोदेति सूर्यः, सूर्यः एव तस्य भीषा एव, तस्य भयेन एव प्रतिदिनम् आगच्छति, एकस्मिन्नपि दिने सः विरामं न स्वीकरोति। अतः वालयति, चालयति, वर्तयति, भीषयति सर्वान् इति कारणेन सः बालकः। शिशुः अस्ति इति कारणेन सः बालकः नास्ति। अथवा एवं रीत्या बहवः अर्थाः वक्तुं शक्यन्ते व्याख्याकारैः, तत्र इमे सर्वेपि अंशाः उक्ताः वर्तन्ते। अग्रे गच्छामः। महार्ह वैढूर्य किरीट कुण्डल त्विषा परिष्वक्त सहस्र कुन्तलम् उद्दाम काञ्चङ्गद कङ्कणादिभिर्विरोचमानं वसुदेव ऐक्षत। यदा वसुदेवः ऐक्षत, यदा वसुदेवः दृष्टवान्, तदा तस्य पुत्रः एवम् आसीत्, महार्ह वैढूर्य किरीट कुण्डल सर्वं धृतवान् आसीत्। तदर्थमेव अहं पूर्वम् उक्तवान्, कृष्णः उत्पन्नः इति न वक्तव्यं, कृष्णः अवतीर्णः इति वक्तव्यम्। अधुना काले तु माम् आरभ्य, मां स्वीकृत्य सर्वेषां कृते बहूनि अपत्यानि न सन्ति। एकः वा पुत्रः पुत्री अथवा पुत्रद्वयं पुत्रीद्वयं भवति, ततोपि अधिकाः पुत्राः सन्ततिः नास्ति। किमर्थम् इत्युक्ते तेषां पोषणे महान् व्ययः अपेक्षते। अधुना काले धनम् अपेक्षितं भवति, तेषां शिक्षणं, पालनं, पोषणं बहु आयाससाध्यमस्ति। इति कारणेन सर्वेषां कृते एकः पुत्रः, पुत्रद्वयम्, अपत्यत्रयम् इति कस्यापि नास्ति प्रायः। यदि एवं चिन्तयामः, कृष्णसदृशः पुत्रः अस्माकं गृहेपि उत्पन्नः इति चिन्तयामः। तादृशम् एकं सुवर्णमयं किरीटम्, एवं कौस्तुभमणिः, एवं कर्णकुण्डले,
एतत् सर्वं स्वीकृत्य धृत्वा कश्चन शिशुः उत्पन्नश्चेत् तस्य पोषणार्थं व्ययः एव न अपेक्षितः। एतत् सर्वम् एतानि सर्वाणि आभरणानि स्वीकृत्य वित्तकोशे स्थापयामः, तेनैव तस्य पोषणं, शिशोः पोषणं पालनं सर्वं भवितुमर्हति। ब्याङ्क् मध्ये तत् सर्वं स्थापयामश्चेत् एतेनैव भवति। कोऽपि एवम् अस्माकं गृहे न उत्पद्यते खलु। अतः अस्माकं गृहे शिशवः उत्पद्यन्ते। वसुदेवस्य शिशुः पुत्रः अवतीर्णः, सः येन रूपेण वैकुण्ठे आसीत् तेनैव रूपेण सः कारागृहे आगतः। अतः तादृशरूपेण सः वर्तते। तादृशं पुत्रं दृष्ट्वा सन्तुष्टः सन् वसुदेवः कृष्णावतारोत्सव सम्भ्रमोस्पृशत् मुदा द्विजेभ्यो अयुतमाप्लुतो गवाम्। सः गोदानम् अपि तदा कृतवान् इति वर्तते। अयुतं 10,000 गाः सः दत्तवान् इत्यस्ति। सर्वेषां मनसि प्रश्नः भवति खलु। वसुदेवः अस्ति कारागृहे, तत्र कुत्र वा गावः सन्ति? भवतु गोदानं स्वीकर्तुं कारागृहे कः प्रविष्टवान् ब्राह्मणः दानं स्वीकर्तुं, कथं वा सः दानं दत्तवान्? एतादृशाः प्रश्नाः श्रीमद्भागवते वर्तन्ते। तर्हि अस्य प्रश्नस्य उत्तरं किं वा भवितुमर्हति, वयं श्वः पश्यामः। सर्वेभ्योऽपि धन्यवादाः, एतावत्पर्यन्तं भवन्तः सर्वेपि श्रुतवन्तः इति कारणेन। अस्तु, धन्यवादः। धन्यवादाः। ಧನ್ಯವಾದ ಧನ್ಯವಾದ ಗುರುಜಿ. ಧನ್ಯವಾದ ಆಚಾರ್ಯ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದः. धन्यवाद। नमस्ते नमस्ते नमस्ते। ಧನ್ಯವಾದ धन्यवाद।